वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे एतदस्ति 31तमं सत्रम्। वयं पूर्वतने सत्रे पुस्तके 14,100तमे पृष्ठे आचार्य आशीः प्रार्थये इति वाक्यं परिशीलितवन्तः। इदानीं ततः अग्रिमं वाक्यं परिशीलयाम तावत्। वाक्यमस्ति अहम् अद्य मित्रं गृहम् आहूतवान् अस्मि। अहम् अद्य मित्रं मम गृहम् आहूतवान् अस्मि। मित्रं गृहम् आहूतवान् अस्मि इति वाक्यं दोषाय। स्त्री यदि वदति सखीं मम गृहम् मम गृहम् आहूतवती अस्मि इति वदति चेदपि सखीं गृहम् आहूतवती इति वाक्यमपि दोषाय। मित्रम् अथवा सखीं गृहं प्रति आहूतवान्। स्त्री चेत् आहूतवती। मित्रं गृहं प्रति आहूतवान् अथवा सखीं गृहं प्रति आहूतवती इति प्रयोगः वरम्। किमर्थम् इति चेत् आह्वयतिः न द्विकर्मकः। आह्वयति इत्यत्र ह्वेञ् धातुः अस्ति। सः धातुः द्विकर्मकः नास्ति। एतस्मिन् वाक्ये तु मित्रं गृहं चेति कर्मद्वयं प्रयुक्तम् अस्ति। सखीं गृहम् आहूतवती इति वाक्ये तु सखीमिति गृहमिति कर्मद्वयं प्रयुक्तम् अस्ति। अतः मध्ये प्रतिशब्दस्य निवेशनात् गृहं प्रति इति प्रतिशब्दस्य निवेशनात् तु प्रतियोगे द्वितीया भवति इति गृहशब्दात् द्वितीया विभक्तिः साधुः भवति। आह्वयतेः स्थाने निमन्त्रयतेः उपयोगः अपि वरं स्यात्। आहूतवान् इति न वदामि, निमन्त्रितवान् निमन्त्रितवती तथा प्रयोगः अपि योग्यः भवेत्। गृहं प्रति आह्वानम् अभिमुखीकरणम् इत्यर्थम्। आदरपूर्वकं निमन्त्रणम्। अतः निमन्त्रयति इति प्रयोगः एव वरं भवेत्। कथमपि भवतु नाम मित्रं गृहं प्रति आहूतवान् अथवा निमन्त्रितवान् एवं प्रयोगः वरम्। अग्रिमं वाक्यमस्ति सः मित्रं नगरं प्रेषयित्वा आगतवान्। मित्रम् अन्यत् नगरं प्रति प्रतिष्ठते। एषः किं करोति? मित्रं बसस्थानकपर्यन्तं वा रेलयानस्थानकपर्यन्तं वा नयति, तं प्रापयति, यानम् आरोपयति, गृहम् आगत्य वदति अहं मित्रं नगरं प्रेषयित्वा आगतवान्। अत्रापि नगरं प्रति प्रेषयित्वा इति प्रयोक्तव्यं। नगरं प्रेषयित्वा न
नगरं प्रति प्रेषयित्वा इति वक्तव्यम्। किमर्थम् इति चेत् प्रेषयित्वा इत्यत्र प्रेषृ धातुः अस्ति। प्रेषृ धातुः सकर्मकमात्रं न तु द्विकर्मकः। मित्रं नगरं प्रेषयित्वा इति द्विकर्मकवत् प्रयोक्तुम् अनुमतिः नास्ति। प्रेषृ धातुः सकर्मकमात्रं न तु द्विकर्मकः। अत्र वाक्ये तु मित्रशब्दः नगरशब्दः च कर्मत्वेन प्रयुक्तः। सकर्मकमात्रस्य कर्मद्वयं भवितुं न अर्हति अन्यन्तावस्थायाम्। ण्यन्तावस्था न अन्यन्तावस्था, अन्यन्तावस्थायां कर्मद्वयं भवितुं नार्हति। अतः नगरशब्दोत्तरं प्रतिशब्दः प्रयोक्तव्यः। प्रतियोगे द्वितीयः। अतः नगरशब्दोत्तरं श्रूयमाणा द्वितीया उपपन्ना भवति। अन्यथा सकर्मकमात्रस्य धातोः द्विकर्मकत्वेन प्रयोगः अनुपपन्नः एव स्यात्, अयोग्यः भवितुमर्हति। तस्मात् कारणात् शब्दस्य प्रयोगकरणेन वाक्ये शुद्धताम् आनेतुं शक्नुमः। अतः सः मित्रं नगरं प्रति प्रेषयित्वा आगतवान्, एवं वाक्यं शुद्धं भवति। अग्रिमं पृष्ठं, पृष्ठसंख्या 115। तत्र प्रथमं वाक्यम् अस्ति, माता शिशवे क्षीरं पाययति। माता शिशवे क्षीरं पाययति। शिशवे पाययति इति प्रयोगः दोषाय। तर्हि किं वक्तव्यं? माता शिशुं क्षीरं पाययति इति प्रयोक्तव्यम्। प्रथमवाक्ये शिशवे इति शिशुशब्दस्य चतुर्थी विभक्तेः प्रयोगः कृतः अस्ति। सः दोषः शिशुं क्षीरं पाययति। शिशुम् इति द्वितीया विभक्तेः प्रयोगः कृतः अस्ति। एषः प्रयोगः शुद्धः। शिशवे इति स्थाने शिशुम् इति वक्तव्यम्। किमर्थम् इति चेत् गतिबुद्धि इति सूत्रेण गति बुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मकाणाम् अणि कर्ता सः नौ इति दीर्घं सूत्रमस्ति। तेन गतिबुद्धि इत्यादि सूत्रेण अन्यन्तस्य कर्तुः कर्मसंज्ञा विहिता। सूत्रं वदति, किंचित् स्पष्टीकरोमि। गति नाम गत्यर्थकाः ये धातवः सन्ति। बुद्धि नाम बुद्ध्यर्थकाः ये धातवः सन्ति। प्रत्यवसानं, प्रत्यवसानं नाम भक्षणम् इत्यर्थः। भक्षणं स्यात् पानमपि भवितुमर्हति, तद् प्रत्यवसानम् इति कथ्यते। तो प्रत्यवसानार्थकाः ये धातवः सन्ति तेषां गति बुद्धि प्रत्यवसान शब्दकर्मकाः धातवः। केषाञ्चित् धातूनां कर्म शब्दः एव भवति, तादृशधातूनाम्। अकर्मकाणाम्, अकर्मकाः ये धातवः भवन्ति तेषां धातूनाम् अणि नाम अणिजन्तावस्थायाम्, अणि नाम अणिजन्तावस्थायां कर्ता, यः कर्ता अस्ति सः कर्ता, नि नाम निजन्तावस्थायां
कर्म भवति। सः नौ नौ नाम निजन्तावस्थायां, सः निजन्तावस्थायां कर्म भवति इति सूत्रस्य अर्थः। श्रोतारः दर्शकाः बहवः प्राथमिकस्तरस्य भाषाभ्यासिनः इति मत्वा वदन्नस्मि। सर्वेषामपि धातूनां निजन्तरूपाणां प्रयोगः भवति। गच्छति गमयति, पठति पाठयति, लिखति लेखयति, वक्ति वाचयति, वदति वादयति। अत्र सर्वत्र मया द्वितीयवारं यद्रूपं प्रयुक्तमस्ति तत्सर्वमपि निजन्तम् अस्ति। एतादृशानि यानि निजन्तरूपाणि प्रयुज्यन्ते तस्मिन् समये कः नियमः आश्रयणीयः इति एतेन सूत्रेण उक्तम् अस्ति। पठति इति तत्र निजन्तं नास्ति, अतः पठति इति अनिजन्तावस्था। पाठयति इत्यत्र निजन्तम् अस्ति, अतः पाठयति इति निजन्तावस्था। अतः अनिजन्तावस्था निजन्तावस्था इति अवस्थाद्वयमस्ति। गति बुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मकाणाम् अणि नाम अनिजन्तावस्थायां यः कर्ता भवति सः निजन्तावस्थायां कर्म भवति। कर्म भवति चेत् तस्य द्वितीयविभक्तिः भवति। एकम् उदाहरणं स्मरामः। पुत्रः शालां गच्छति। गच्छति इति अनिजन्तप्रयोगः वयं ज्ञातवन्तः। पुत्रः शालां गच्छति। गच्छति इति निजन्ते गमयति इति भवति। गमयति। पिता पुत्रं शालां गमयति। पुत्रः शालां गच्छति इति वाक्ये पुत्रः इति कर्ता अस्ति। पिता पुत्रं शालां गमयति इत्यत्र पूर्वतनवाक्ये यः कर्ता आसीत् पुत्रः सः कर्म अभवत्। पिता पुत्रं शालां गमयति। अतः अनिजन्तावस्थायां यः कर्ता अस्ति सः निजन्तावस्थायां कर्म भवति। केषु इति चेत् केषु धातुषु सत्सु इति चेत् एते धातवः गति बुद्धि प्रत्यवसानार्थ शब्दकर्मकाः धातवः। एतेषां किञ्चित् इदानीं पठामः। गतिबुद्धि इति सूत्रेण अन्यन्तस्य कर्तुः कर्मसंज्ञा विहिता। अतः शिशुम् इति द्वितीयान्तं प्रयोक्तव्यम्। एतद्वाक्यम् इदानीं स्वीकुर्मः। माता शिशवे क्षीरं पाययति इति वाक्यं। तत्र पिबति इति अनिजन्तावस्थायां शिशुः क्षीरं पिबति। माता शिशुं क्षीरं पाययति। किमर्थम् इति चेत् गति बुद्धि प्रत्यवसानार्थकम्। इदानीं पानम् इति यदस्ति तद् प्रत्यवसानं। तस्मात् कारणात् तस्य द्वितीयविभक्तिः भवति। कर्मसंज्ञा अस्ति द्वितीयविभक्तिः भवति। अतः शिशुम् इति द्वितीयान्तं प्रयोक्तव्यम्। शिशुः क्षीरं पिबति। पिबति इति अन्यन्तोपेतं क्रियापदम्। पानक्रियायाः कर्ता तु शिशुः। अतः एतस्य अन्यन्तकर्ता इति व्यवहारः। अन्यन्त व्यवस्थायाम् अन्यन्तदशायां स्थितः कर्ता। माता शिशुं क्षीरं पाययति इत्यत्र पाययति इत्येतत् ण्यन्तोपेतं क्रियापदम्। निजन्तोपेतं ण्यन्तोपेतं क्रियापदम् अस्ति।
ण्यन्तस्य प्रयोगे अण्यन्तस्य कर्तुः शिशोः कर्मसंज्ञा। पूर्वं शिशुः यद्यपि कर्ता आसीत्, इदानीं तस्य शिशोः ण्यन्तावस्थायां कर्मसंज्ञा। अतः शिशुं क्षीरं पाययति इति प्रयोगः। वयं मातृभाषा प्रभावकारणतः माता पुत्राय क्षीरं पाययति, शिशवे क्षीरं पाययति इत्यादि वाक्यानि कदाचित् वदेम, तत् असाधु। वक्तव्यं माता शिशुं क्षीरं पाययति, माता पुत्रं क्षीरं पाययति, एवं प्रयोगः करणीयः। एवमेव गत्यर्थकानां, बुद्ध्यर्थकानां, प्रत्यवसानार्थकानां, शब्दकर्मणाम्, अकर्मकाणां च धातूनां विषये व्यवस्था ज्ञेया। किञ्चित् स्पष्टीकरोमि। गत्यर्थकाः केचन धातवः भवन्ति। येषां धातूनाम् अर्थः गतिः, गमनम् इति भवति। गच्छति इति क्रियापदं वयं जानीमः एव। एवमेव व्रजति इति क्रियापदमस्ति, अटति इति क्रियापदमस्ति, भ्रमति इति क्रियापदमस्ति। एते सर्वेपि गमनम् इति अर्थमेव यच्छन्ति। ये ये गत्यर्थकाः धातवः सन्ति तेषां सर्वेषाम् अणियः कर्ता सः नौ कर्म भवति। द्वितीयमस्ति बुद्ध्यर्थकानां। केचन बुद्ध्यर्थकाः धातवः सन्ति। बुध्यते इत्यस्ति, बोधति इत्यस्ति। एतादृशाः बुद्ध्यर्थकाः धातवः। पुनः प्रत्यवसानार्थकाः धातवः। प्रत्यवसानं नाम पूर्वमुक्तवान् अहम्, आहारस्वीकरणं, भक्षणमपि भवितुमर्हति, पानमपि भवितुमर्हति। प्रत्यवसानार्थकाः ये धातवः सन्ति ते। अनन्तरं शब्दकर्मकाः धातवः। येषां शब्दः एव कर्म भवति, तादृशाः। उदाहरणमस्ति अग्रे, इतोपि स्पष्टं भवति। तथैव अकर्मकाः धातवः वयं जानीमः। स्नाति, तिष्ठति, उपविशति, एते सर्वे अकर्मकाः। अकर्मकाणां धातूनां च अणिजन्तावस्थायां यः कर्ता अस्ति सः निजन्तावस्थायां कर्म भवति इति एका व्यवस्था अस्ति। एषा व्यवस्था ज्ञेया। ज्ञेया नाम ज्ञातव्या। प्रत्यवसानं नाम भक्षणं। दत्तमस्ति भक्षणं नाम घनवस्तुनः भक्षणं केवलं न, जलमयं यदस्ति तस्य पानमपि भवितुमर्हति। एकैकम् उदाहरणं यथा, एकैकमपि उदाहरणं। गत्यर्थकस्य एकम् उदाहरणं, बुद्ध्यर्थकस्य तेन क्रमेण। गत्यर्थकं यथा पिता पुत्रं विद्यालयं गमयति। अणिजन्तं प्रयोगं वयं स्मरामः। पुत्रः विद्यालयं गच्छति। पिता पुत्रं विद्यालयं गमयति। पुत्रम् इति किमर्थं द्वितीया विभक्तिः आगता इति चेत्, गच्छति इति धातुः गत्यर्थकः अस्ति। अन्यत् वाक्यम् इत्युक्ते क्रियापदान्तरं चिन्तयितुमपि शक्नुमः। चलति इति क्रियापदमस्ति। चलति चेत् पुत्रः विद्यालयं चलति, पिता पुत्रं विद्यालयं चालयति वक्तुं शक्नुमः।
गत्यर्थकधातुः चेत्। अग्रे बुद्ध्यर्थकः धातुः, तस्य उदाहरणं शिष्यः व्याकरणं बुध्यते, बुध्यते अवगच्छति इत्यर्थे। बोधति इत्यपि क्रियापदमस्ति, बुध्यते इत्यपि क्रियापदमस्ति। शिष्यः व्याकरणं बोधति अथवा शिष्यः व्याकरणं बुध्यते, एतद्द्वयमपि अणिजन्तं रूपम् अस्ति, अणिजन्तं वाक्यं। निजन्ते किं भवति? अध्यापकः शिष्यं व्याकरणं बोधयति। तद् बुध्यते इति वा भवतु, बोधति इति वा भवतु, द्वयोरपि निजन्ते बोधयति इत्येव रूपं भवति। प्रथमवाक्ये शिष्यः व्याकरणं बोधति, शिष्यः कर्ता आसीत्। इदानीं द्वितीयवाक्ये अध्यापकः शिष्यं व्याकरणं बोधयति, शिष्यस्य कर्मत्वम् आगतम्, अतः तत्र द्वितीया विभक्तिः आगता। अतः अध्यापकः शिष्यं व्याकरणं बोधयति। तृतीयं वाक्यमस्ति प्रत्यवसानार्थकम्। अर्थं विवृतवान् अस्मि। माता शिशुं क्षीरं पाययति, प्रसिद्धं वाक्यं। माता शिशुं क्षीरं पाययति, स्तन्यं पाययति, एतादृशं वाक्यम्। अग्रिममस्ति शब्दकर्मकम्। इत्युक्ते यत्र शब्दः एव कर्म भवति तादृशम्। शिष्या गीतं गायति, शिष्या गीतं गायति, एतद् अणिजन्तोपेतं वाक्यं, निच नास्ति। शिष्या गीतं गायति। गीतं गायति इत्यत्र गीतं तत्र कर्म किमस्ति? गीतं गायति इत्युक्ते शब्दान् खलु उच्चारयति, अतः शब्दः एव तत्र कर्म अस्ति। अतः शिष्या गीतं गायति इति अणिजन्तोपेतं वाक्यम्। निजन्तोपेतं वाक्यम् अध्यापिका शिष्यां गीतं गापयति। शिष्या गीतं गायति इति अणिजन्तावस्थायां शिष्या कर्तृपदम् आसीत्। निजन्तवाक्ये तु शिष्यायाः कर्मत्वम् आगतमस्ति, अतः तस्यापि द्वितीया विभक्तिः। अध्यापिका शिष्यां गीतं गाययति। अन्तिमं वाक्यमस्ति अकर्मकं भवेत्। माता शिशुं शाययति। अणिजन्तं वाक्यं भवति शिशुः शेते, शिशुः शेते। माता शिशुं शाययति, शाययति इति निजन्तं रूपम्। शिशुः शेते, तस्मिन् वाक्ये शिशुः कर्ता अस्ति। माता शिशुं शाययति, अस्मिन् निजन्तावस्थायां शिशुः एव कर्ता अस्ति। शिशोः न क्षन्तव्यं, कर्म अस्ति, अतः शिशोः कर्मत्वम् आगतमस्ति, अतः द्वितीया विभक्तिः। माता शिशुं शाययति। एवम् एतस्य सूत्रस्य अर्थः सम्यक् अवगन्तव्यः। गति बुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मकाणाम् अणि यः कर्ता अस्ति सः नौ नाम निजन्तावस्थायां कर्म भवति। तस्य अर्थं सम्यक् जानीमः चेत् बहवः क्लेशाः परिहृताः भवन्ति। अग्रिमं वाक्यं पश्यामः। गुरुः शिष्याय व्याकरणं बोधयति। अथवा अन्यत् वाक्यं गुरुः शिष्याय वेदं पाठयति।
शिष्याय इति उभयत्रापि चतुर्थी विभक्तिः प्रयुक्ता अस्ति। शिष्याय व्याकरणं बोधयति, शिष्याय वेदं पाठयति इति वाक्यद्वयमपि असाधु। शिष्यं व्याकरणं बोधयति, शिष्यं व्याकरणं पाठयति इति प्रयोक्तव्यम्। किमर्थम् इति चेत् प्रथमवाक्ये बुद्ध्यर्थकधातोः व्याकरणं बोधयति, बोधनम् इति तु बुद्ध्यर्थकम् अस्ति, अतः बुद्ध्यर्थकस्य धातोः प्रयोगः अस्ति। द्वितीये तु वेदं पाठयति, वेदस्य पठनं नाम शब्दस्यैव उच्चारणं, शब्दकर्मत्वम् आगतमस्ति, अतः द्वितीयवाक्ये शब्दकर्मकधातोः च सद्भावात् गतिबुद्धि इति सूत्रेण अन्यन्तकर्तुः नाम शिष्यस्य कर्मसंज्ञा कुत्र निजन्तप्रयोगे, तस्मात् शिष्यम् इति द्वितीयान्तमेव प्रयोक्तव्यम्। निजन्तानां विषये केचन अंशाः अत्र उक्ताः सन्ति। इतोपि अधिकं ज्ञातुम् इच्छन्ति चेत् अस्माभिः अन्यदपि पुस्तकं प्रकाशितम् अस्ति। ग्रन्थकारः पादटिप्पणीं लिखति, निजन्तसम्बद्धानां सर्वेषां नियमानां ज्ञानाय नत्वनिजन्तपुस्तकं द्रष्टव्यम्। नत्वनिजन्तम् इति पुस्तकं संस्कृतभारत्या एव प्रकाशितमस्ति। अत्यन्तं लघ्वाकारकं पुस्तकं। कारकनामके पुस्तके तु विषयमेतत् अधिकृत्य शास्त्रीयं विवरणं प्रदत्तमस्ति, शास्त्रीयं विवरणमस्ति। अतः नत्वनिजन्तं तथैव कारकम् इति पुस्तकद्वयं यदि सम्यक् परिशील्यते अस्माकं सर्वेपि संशयाः निवारिताः भविष्यन्ति। कुत्र लभ्यते तद् पुस्तकम् इति पृच्छन्ति चेत् संस्कृतभारत्याः वेब्सैट् गच्छन्ति चेत् वयं गृहे एव उपविश्य पुस्तकस्य निमित्तम् आर्डर् दातुं शक्नुमः। सप्ताहाभ्यन्तरे पुस्तकम् आगमिष्यति। भवतु नाम। अग्रिमं वाक्यं पृष्ठसङ्ख्या अस्ति 116। तत्र वाक्यमस्ति कलाकारः प्रेक्षकेभ्यः चित्रं दर्शयति। कश्चन कलाकारः अस्ति, सः सुन्दरं चित्रं निर्मितवान् अस्ति। चित्रं निर्माय तावता सः सन्तुष्टः न भवति, अन्येभ्यः दर्शयित्वा तेषां प्रतिस्पन्दं ज्ञातुम् इच्छति सः। अतः सः कलाकारः किं करोति, चित्रं प्रेक्षकेभ्यः दर्शयति। मातृभाषायां प्रायः चतुर्थीविभक्तेः प्रयोगः क्रियते। तद्वद् संस्कृतेनापि प्रेक्षकेभ्यः दर्शयति इति वाक्यप्रयोगः कृतः अस्ति। वयमपि एतादृशं वाक्यं वदामः एव। अहं भवद्भ्यः पुस्तकं दर्शयामि। मम हस्ते पुस्तकम् अस्ति, अहं भवद्भ्यः पुस्तकं दर्शयामि। भवद्भ्यः चतुर्थीविभक्तेः प्रयोगं कृतवान्। एवमेव कलाकारः प्रेक्षकेभ्यः चित्रं दर्शयति इति चतुर्थीविभक्तिसहितं वाक्यं प्रयुक्तमस्ति। किम् अस्य वाक्यस्य साधुत्वम् अस्ति इति प्रश्नः। प्रेक्षकेभ्यः दर्शयति इति प्रयोगः न दोषाय। प्रथमम् इदं स्मर्तव्यम्। गतिबुद्धिप्रत्यवसानार्थ शब्दकर्माकर्मकाणाम् अणिकर्ता सः नौ कर्म भवति इत्युक्तमस्ति।
तदनन्तरम् एकं वार्तिकम् उक्तमस्ति। वार्तिके अस्ति दृशेश्च इति वार्तिकम्। दृश् धातोः प्रयोगः क्रियते चेदपि अणिजन्तावस्थायां यः कर्ता अस्ति तस्य निजन्तावस्थायां कर्मत्वं भवति। तदा कर्मणः द्वितीया विभक्तिः। एतद्वाक्यं कलाकारः प्रेक्षकाः चित्रं पश्यन्ति, प्रेक्षकाः चित्रं पश्यन्ति, अणिजन्तं वाक्यं। कलाकारः चित्रं दर्शयति। पूर्वतनवाक्ये प्रेक्षकाः पश्यन्ति इत्यासीत्। प्रेक्षकाः इत्यस्य कर्मत्वम् आगतं चेत् द्वितीया विभक्तिः भवति। तदा तु कलाकारः प्रेक्षकान् चित्रं दर्शयति। कलाकारः प्रेक्षकान् चित्रं दर्शयति। पूर्वं मया उक्तं वाक्यम् अहं भवतः पुस्तकं दर्शयामि, भवद्भ्यः न भवतः पुस्तकं दर्शयामि इति द्वितीया विभक्तिः वक्तव्या इति वार्तिकं वदति। इदानीं चिन्तनं क्रियते। प्रेक्षकेभ्यः दर्शयति इति प्रयोगः न दोषाय। दृशेश्च इति वार्तकेन दर्शयतेः प्रयोगे कर्मसंज्ञा विहिता अस्ति। कौमुद्याः उदाहरणं तु गुरुः भक्तान् हरिं दर्शयति। गुरुः भक्तान् हरिं दर्शयति। भक्तः हरिं पश्यति, अणिजन्तं वाक्यं। गुरुः भक्तान् हरिं दर्शयति इति निजन्तसहितं वाक्यम्। अत्र भक्तान् इति द्वितीयविभक्तेः प्रयोगः अस्ति। अतः प्रेक्षकान् चित्रं दर्शयति इति भवेत् खलु इति प्रश्नः। किन्तु लोके अन्यन्तकर्तुः चतुर्थी अपि दृश्यते। लोके दृश्यते। लोके इत्युक्ते सामान्यानाम् अस्मादृशानां प्रयोगेषु इति केवलं न। वयं तु तथा वदामः एव। लोकेपि दृश्यते। शिष्टप्रयोगाः अपि चतुर्थ्यन्त प्रयुक्ताः बहुधा दृश्यन्ते। यान् वयं शिष्टाः इति चिन्तयामः, वाक्यप्रयोगे प्रमाणभूताः इति चिन्तयामः, तेषां प्रयोगेपि चतुर्थी विभक्तिः दृश्यते। अतः अन्यन्तकर्तुः चतुर्थी न दुष्यति। वयम् अन्यन्तकर्तुः चतुर्थी विभक्तिं प्रयुज्य यदि वाक्यं वदेम तर्हि दोषः न भवति। तर्हि के ते शिष्टप्रयोगाः? केचन प्रयोगाः दर्शिताः सन्ति। शिष्टप्रयोगाः यथा तत्तद्भूमिपतिः पत्न्यै दर्शयन् प्रियदर्शनः अपि लङ्घितमध्वानं बुबुधेन बुधोपमः इति रघुवंशे कालिदासस्य प्रयोगः। कालिदासः लिखति, दिलीपमहाराजः सन्तानार्थाय विधिम् आचरितुं गुरोः वसिष्ठस्य आश्रमं प्रति गच्छति। मार्गस्य सुन्दरं विवरणं सर्वं कृतमस्ति। तत्र हंसाः एवं मालामिव तत्र किं रचयन्ति, तथैव गोपाः मार्गसमीपम् आगच्छन्ति, वने विविधाः वृक्षाः सन्ति। एवं सुन्दरं यद्यद् दृश्यते तत्सर्वमपि सः पत्न्यै दर्शयति। तत्तद्भूमिपतिः पत्न्यै दर्शयन् प्रियदर्शनः। दर्शयति, पत्नी पश्यति इति अणिजन्तं वाक्यं। पतिः नाम भूपतिः पत्नीं दर्शयति इति भवेत् वस्तुतः। तत्तत् पत्नीं दर्शयति।
दृशेश्च इति वार्तिकं यदि अनुसरामः भूपतिः तत्तत् पत्नीं दर्शयति इति वक्तव्यम्। किन्तु कालिदासः स्वयं लिखति तत्तद्भूमिपतिः पत्न्यै दर्शयन् प्रियदर्शनः। पत्न्यै इति चतुर्थी विभक्तेः प्रयोगं कालिदासः कृतवान् अस्ति। द्वितीयम् उदाहरणं धनुर्दर्शय रामाय इति होवाच पार्थिवम्। बालकाण्डे सप्तषष्टितमे सर्गे एषः श्लोकः अस्ति। विश्वामित्रमहर्षिः रामलक्ष्मणाभ्यां सह जनकमहाराजस्य राजभवनं गच्छति। तत्र विशिष्टं किञ्चित् शिवधनुः अस्ति इति सर्वे जानन्ति एव। विश्वामित्रः जनकं वदति तत् धनुः अस्ति खलु, तद्धनुः दर्शयतु। कस्मै? रामाय। वाक्यमस्ति धनुः दर्शय रामाय इति होवाच पार्थिवम्। विश्वामित्रः पार्थिवं जनकम् उवाच। किमिति? तद्धनुः दर्शय। कस्मै दर्शय? रामाय दर्शय। रामः धनुः पश्यति इति अणिजन्तोपेतं वाक्यम्। अनन्तरं जनकः रामाय धनुः दर्शयति, निजन्तोपेतं वाक्यम्। अत्र रामम् इति नास्ति, रामाय इति प्रयोगः अस्ति। केन कृतः अस्ति प्रयोगः? भगवता वाल्मीकिमहर्षिणा। द्वितीयः शिष्टप्रयोगः। तृतीयः प्रयोगः अस्ति दर्शयामास पार्थाय परमं रूपमैश्वरम्। भगवद्गीतायाम् 11 अध्याये विश्वरूपदर्शनयोगः यः अस्ति तस्मिन् अध्याये दिव्यं चक्षुः प्रथमं सः भगवान् अर्जुनाय ददाति। तदनन्तरं तस्मै पार्थाय परमं रूपं सः दर्शयामास। पार्थः रूपं पश्यति, कृष्णः पार्थाय रूपं दर्शयति। दर्शयामास भूतकालस्य प्रयोगः अस्ति। भगवान् पार्थाय रूपं दर्शयामास, दर्शयति। अत्र त्रिषु अपि वाक्येषु दृशुधातोः प्रयोगः अस्ति। सः दृशेश्च इति वार्तिकम् अनुसृत्य यदि चिन्तनं क्रियते, अणिजन्तावस्थायां यः कर्ता अस्ति तस्य निजन्तावस्थायां कर्मत्वं भवेत्, कर्मणः द्वितीया विभक्तिः भवेत्। अतः पत्नीं दर्शयन् इति प्रथमवाक्ये, धनुः दर्शय रामम् इति द्वितीयवाक्ये, दर्शयामास पार्थम् इति तृतीये वाक्ये भवेत्। किन्तु सर्वत्र चतुर्थी विभक्तिः शिष्टैः प्रयुक्ता अस्ति। अतः कालिदासस्य, वाल्मीकेः, व्यासस्य च तादृशः प्रयोगः अस्ति इति कारणतः सामान्याः वयम् अस्मिन् अर्थे चतुर्थी विभक्तेः प्रयोगं निस्सङ्कोचं कर्तुं शक्नुमः। अग्रिमं वाक्यं वत्से बालाय अन्नं खादय। बालाय अन्नं खादय। गृहे पितामही अस्ति, पुत्री अस्ति, पौत्री अस्ति, पौत्री वा दौहित्री वा सा अस्ति, अथवा पौत्रः। पितामही वदन्ती अस्ति वत्से बालाय अन्नं खादय। किन्तु बालाय अन्नं खादय इति वाक्यम् अशुद्धम्। किमर्थं? प्रश्नः उत्पन्नः भवति। वयं सूत्रं जानीमः, गति बुद्धि प्रत्यवसानार्थ शब्द कर्म अकर्मकाणाम्
अणिकर्ता सः नौ कर्म इति भवति। खादति नाम भक्षणं, भक्षणं नाम प्रत्यवसानम्, अतः तस्य कर्मत्वं भवेत्। तर्हि किं भवेत् इति चेत् बालम् अन्नं खादय इति वक्तव्यम् इति सामान्यः तर्कः वदति। पठामः। बालाय अन्नं खादय इति वाक्यम् अशुद्धम्। तर्हि बालम् अन्नं खादय इति वक्तव्यं वा इति पृच्छ्यते चेत् तदपि न। बालेन अन्नं खादय, बालेन तृतीया विभक्ति, बालेन अन्नं खादय इति वक्तव्यम्। किमर्थम् इति चेत् ण्यन्ते गतिबुद्धि प्रत्यवसानार्थ शब्दकर्मकाणाम् अकर्मकाणाम् अणिकर्ता सः नौ इत्यादिना अन्यन्तकर्तुः यत् कर्मत्वं प्राप्तं तत् निषिद्धम् आदिखाद्योर्न इति वार्तिकेन। उत्सर्गः इत्युच्यते, अपवादः इत्युच्यते। उत्सर्गः इत्युक्ते सर्वेषाम् एवं व्यवस्था इति उच्यते। अनन्तरं तस्य अपवादः उच्यते न एतावतां नास्ति इति उच्यते। इदानीं किमुक्तमस्ति? गत्यर्थकाः ये सन्ति, बुद्ध्यर्थकाः ये सन्ति, प्रत्यवसानार्थकाः ये सन्ति, शब्दकर्मकाः ये सन्ति, अकर्मकाः ये सन्ति, तेषां सर्वेषामपि अणिजन्तावस्थायां यः कर्ता भवति सः निजन्तावस्थायां कर्म भवति इति पूर्वम् उक्तम्। तत्र प्रत्यवसानार्थकाः ये सन्ति, प्रत्यवसानं नाम खादनं वा भक्षणं वा इत्यादिकं, प्रत्यवसानार्थकाः धातवः ये सन्ति, पञ्चशाः स्युः, दशाधिकापि स्युः, अप्रसिद्धाः अपि स्युः, तेषु आदिखाद्योर्न इति एकं वार्तिकम् अस्ति। आदि नाम अत्ति, अदभक्षणे इति एकः धातुः अस्ति। बालः ओदनम् अत्ति, खादति इत्येव अर्थः। तथैव खादति तत् जानीमः। आदिखाद्योः न इति वार्तिकम्। पूर्वतनं यदुक्तमस्ति तत् अदभक्षणे धातोः कादृभक्षणे धातोः अन्वितं न भवति। अतः बालम् अन्नं खादय इत्यपि न भवति। यदि अन्वितं भवति, कर्मत्वं भवति, द्वितीया विभक्तिः भवति। बालम् अन्नं खादयति इति भवति, किन्तु तद् न भवति। बालात् चतुर्थी तु कुत्रापि न दृष्टपूर्वा। बालाय अन्नं खादय इति वदामः किल, मातृभाषा प्रभावकारणतः वयं तथा वदेम, किन्तु तादृशः प्रयोगः संस्कृते कुत्रापि दृष्टपूर्वः नास्ति। अतः सा हेया एव, हेया नाम परित्यक्तव्या एव। बालेन इति तृतीया एव प्रयोक्तव्या। अतः बालाय न, बालम् इत्यपि न। यद्यपि बालम् इति अभविष्यत्, किन्तु गतिबुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मकाणाम् अणिकर्ता सः नौ इति सूत्रेण द्वितीया विभक्तिः अभविष्यत्। किमर्थं? किन्तु द्वितीया विभक्तेः अनन्तरम् आदिकाद्योर्न इति विशिष्टं वार्तिकम् अस्ति। आगतमपि द्वितीया विभक्तिम् एतद्वार्तिकं वारयति। तदा तृतीया विभक्तिः वक्तव्या भवति। तदा तु बालेन इत्येव वक्तव्यं भवति। तदा वाक्यं वत्से बालेन अन्नं खादय। स्मर्तव्यं, यदि भक्षयति इति क्रियापदस्य स्वीकारं कुर्मः तर्हि बालम् अन्नं भक्षय, भक्षयति इत्यस्ति। अणिजन्तेपि भक्षयति इत्येव, निजन्तेपि भक्षयति इत्येव, रूपं समानम्, अणिजन्ते णिजन्ते च।
भक्षयतेः उपयोगं कुर्मः चेत् वत्से बालम् अन्नं भक्षय। अत्ति क्रियापदं स्वीकुर्मः चेत् शिशुः अत्ति, माता शिशुम् आदयति, अतः माता शिशुम् अन्नम् आदयति। आदिकाद्योर्न, अतः न भवति, शिशुम् इति न भवति, अत्ति, अतः माता शिशुना अन्नम् आदयति। अत्ति चेदपि न भवति, खादति चेदपि न भवति। आदयति खादयति इति निजन्तं रूपं यदस्ति तयोः प्रयोगावसरे कर्मत्वं न भवति, द्वितीया विभक्तिः न भवति। अन्यत् यत्किञ्चित् प्रत्यवसानार्थकम् अन्यत् क्रियापदं वदामः चेत् यथा भक्षयति तथा अस्ति चेत् तदा तु द्वितीया विभक्तिः भवति। एवं निजन्तविषये किञ्चित् चिन्तनं कृतमस्ति, विशिष्य अस्मिन् सत्रे। एतावता समापयामः। नमो नमः।